श्रीमहालक्ष्मीस्तवः। नारायण उवाच। देवी त्वां स्तोतुमिच्छामि न क्षमाः स्तोतुमीश्वरा। बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः। स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्मनसोः पाराङ्किवाहं जगदम्बिके। परां चतुर्णां वेदानां पारबीजां भवार्णवे। सर्वसस्यादिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा। वेदानां वै वेदविदां जननीं वर्णयामि किं। यया विना जगत्सर्वमबीजं निष्फलं ध्रुवं यथा स्तनन्धयानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं त्वच्चरणाम्भोजे प्रपन्नाः शरणं गतः। नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः। ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः। हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः। सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः। कुपुत्रः कुत्रचित् सन्ति न कुत्रापि कुमातरः। कुत्र माता पुत्रदोषं तं विहाय च गच्छति। स्तनन्दयेभ्यः इव मेहे मातर्देहि दर्शनं। कृपां कुरु कृपासिन्धो त्वमस्मान् भक्तवत्सले। इत्येवं कथितं वत्स पद्मायाश्च शुभावहं। सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। इति श्रीब्रह्मवैवर्तमहापुराणे गणपतिखण्डे द्वाविंशोऽध्याये नारदनारायणसंवादे श्रीलक्ष्मीस्तवः।